शरणमेतश्चरितं परमुच्यते सङ्कटात् मम प्रभवाक्सिंहद्दो दैशवपरिणस्तवा दुरादेव पलयन्ति शरणस्य चरितं मम। ऋषिरुवाच इत्युक्ता सा भगवती। ओम तत्सत्, ओम तत्सत्, ओम तत्सत्। सर्वे शुक्रविनि हतारय वृत्तश्चुरेव निहति तुङ्गे जगदिग्दंशिनि तस्मिन् महग्रेह कुलविक्रमे निशुम्बे च महावेदिति। ओम एवं भगवती देवी सानित्यहपि पूर्वरूप जगत्परिपालनं एतन्मो हेतविश्व शिवविश्वं सा जाति जासिका सविज्ञानं दुस्तरिद्धिं प्रैच्छति व्याप्तं त्रि तत्सकलं ब्रह्माण्डं मुनीश्वर महाकिल्ल महाकाले महामारी स्वरूपाय महामारी स्वरूपाय ओम शैवकाले महामारी शैव शिव भवतेजा स्थितिं करोति भूतानां शैवकाले सनातनी भवकाले निदां शैव लक्ष्मी तदा गृहे शैव भावे तदा लक्ष्मी विनाशाय उपजायते तदा समपूजिता पुष्पै धूपगन्धादि तदा तदादित्य पुत्रांश्च मतिं धर्मे सदा शुभाम् इति श्री मार्कण्डेय पुराणे सार्वण्यमनन्तरे देवी महात्म्ये फलश्रुति नाम। ओम नमः चण्डिकायै नमः। ओम नमः चण्डिकायै नमः। ओम नमः चण्डिकायै नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नो प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नो प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नो प्रचोदयात्। ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव बन्धनं मेतुर्भुक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव वर्धनं मिथुर्भुक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव बन्धनं मेतोर्भुक्ष्यमामृतात्। ॐ नमः श्रीरामचन्द्राय मेदुमधुरवासिने सोमशान्तभद्राय तस्मै श्रीगुरुवे नमः। ॐ नमो श्री कबुलनाथाय नमः। ॐ नमो श्री कबुलनाथाय नमः। ॐ नमो श्री कबुलनाथाय नमः। ॐ हरि ओं तत्सत्। ॐ नमस्ते गुरुवे अस्मिन् पद्मपलाशमलोचने श्री श्री गुरु कबुलनाथ श्री श्री गुरु राम ठाकुर श्री श्री बाबा लोकनाथ श्री श्री गुरु ज्योतिष्वानंद श्री श्री गुरु स्वामी भोलानंद पुरी महाराज रूपायो नमो नमः। श्री श्री चंडी अत देवी सूक्तम अहं रुद्राविरात्रमन्त्रस्य ब्रह्मादृश्यागात्रदिने चन्दांश्याद्य देवी देवता देवी सूक्त जप विनियोग। ओम अहं रुद्रे विश्वो विश्रामहमदित्युते विश्वदेवः अहं मित्रवरुणा विश्वं अहमिन्द्राग्न्यहमशिनो वा अहं सोममहनसं विस्महं तुष्टारमुदा पूजनं भगमहं ददामि द्रवीणं नमस्वादे सुप्राप्य जजमानाय सुन्नाते अहं राष्ट्रि संगमणि पशूनां चिकुतिषि प्रथमा योग्यानां तां मा देवी वेदो पुरत्रा गुरास्तया पूजा वैश्वयनं मया सन्नमति स्वाति। यो प्राणतीय युंश्रतमम् आवन्तवमान्त उपक्रियन्ति श्रुतिश्रुतवसद्देवं ते वदामि अहमेव समिदं वदामि जुष्टं गवृतमनुष्वेवि यं कामयितं त्रमं कृणोमि तं ब्रह्माणं तं सन्तं स्मेरम् अहं रुद्राय दुरातनोमि ब्रह्मदीशे सर्वे हन्तबाहु अहं जलाय समिदं क्रमहं दवा पृथिवी आविवेश अहं सुवे पितरमुष्यमुद्धन् मम जोनिरवसन्त समुद्रे ततो वितिष्ठे भुवनानुविश्य तामुन्दं वस्वामि अहमेव मातीव भवानर्भुवनानि विश्व परो देव परेण पृथिवी तावति महिमासामभुव। ॐ तत्सत्। ॐ तत्सत्। ॐ चतस्करं परिभ्रष्टं मात्रहीनं च उद्भवे पुनः भवत तत्सर्व तत्प्रसादात् महेश्वरी अतोर्गुलचस्तं। ॐ सर्वमंगल मंगल शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायण नमस्तुते। देहि मा सौभाग्यार्घं देहि देवी परमं सुखं रूपं देहि जयं देहि यशो देहि दिशये। ॐ नमः चण्डिकाय नमः। ॐ नमः चण्डिकाय नमः। ॐ नमः चण्डिकाय नमः। ॐ जय तं देवी चामुण्डे जय भूतवाहारिणी जय सर्वगते देवी कालरात्रि नमस्तुते। जयन्ती मंगलकाली भद्रकाली कपालिनी दुर्गाष्टकमादत्रि सहास्वादा नमस्तुते। मधुकैटव विध्वंसि विद्धात्रि वरद नमः। रूपं देहि जयं देहि यशो देहि दिशये महिषासुरनाशि विद्धात्रि वरद नमः। रूपं देहि जयं देहि यशो देहि दिशये धूमनत्र पदे देवी धर्मकमत्तदायिनि रूपं देहि जयं देहि यशो देहि दिशये रक्तबीजपदे देवी छन्नमुन्नविनाशिनि रूपं देहि जयं देहि यशो देहि दिशये निःशुम्भ सुमुन्नाशि त्रिलोक्यशुभे नमः। रूपं देहि जयं देहि यशो देहि दिशये वन्दिताग्नि युगे देवी सर्वसमगदायिनि रूपं देहि जयं देहि यशो देहि दिशये अचिन्तरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि दिशये नतभा सर्वदा चापन्न दुरितमहे रूपं देहि जयं देहि यशो देहि दिशये यस्तद्भक्त भक्तिपूर्वं तां चण्डिके वेदनाशिनी रूपं देहि जयं देहि यशो देहि दिशये चण्डिके शतं युद्धे जयन्ती पावनाशिनी रूपं देहि जयं देहि यशो देहि दिशये देहि सौभाग्यमार्गं देहि देवी परमं सुखं रूपं देहि जयं देहि यशो देहि दिशये विधिः देवी कल्याणं विधिः विबलं श्रियं रूपं देहि जयं देहि यशो देहि दिशये विधिः दिशतं नाशं विधिः बलमुच्चुके रूपं देहि जयं देहि यशो देहि दिशये सुरासुरशिररत्ननिकृष्टचरणम्बुजे रूपं देहि जयं देहि यशो देहि दिशये विद्यावन्तं जनस्थं लोक्यवन्तं मां कुरु रूपं देहि जयं देहि यशो देहि दिशये देवी प्रचण्ड दैत्यदण्ड दैत्यदर्पणिशून्ये रूपं देहि जयं देहि यशो देहि दिशये प्रचण्ड दैत्यदर्पणके चण्डिके प्रणतमाय मे रूपं देहि जयं देहि यशो देहि दिशये चतुर्भुज चतुर्वक्ष संस्थिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशये कृष्णेन संस्थिते सशाब्दिके सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशये हिमाचल सुतानत संस्थिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशये इन्द्राणि पुत्री सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशये देवी भक्त जनद्दमे दत्तानंद हय अम्बिके रूपं देहि जयं देहि यशो देहि दिशये वाज्यां मनोरमं देहि मनोविद्यानुसारिणीं रूपं देहि जयं देहि यशो देहि दिशये तानि दुर्ग संसार सागर चलद्भवे रूपं देहि जयं देहि यशो देहि दिशये इदं तस्सं पठितातु महातस्सं पठनर सप्तशतीं समा ॐ नितर्गलस्थम् ॐ यदस्करं परिवष्टं मात्राहीनं च यद्भवे पुण्यं भवत तत्सर्व तत्स्वादं महेश्वरी। ॐ नमः चण्डिकाय नमः। नमः चण्डिकाय नमः। अत किलकस्थम् ॐ नमः चण्डिकाय नमः। ॐ नमः चण्डिकाय नमः। ॐ मार्कण्डेयवाच विशुद्ध ज्ञानदहाय त्रिविधि दिव्य चक्षुषे श्री प्राप्ति निमित्ताय नमो समाधारिणे सर्वमेतद बीजनत्रनाभिक्लिकं शोभिकैमूर्ति शतं तत्र सिद्धातु चाटुनादिनि कर्माणि सकलानि एतं स्तुतं देवीं येस्तुतबिन्दुन भक्तिदा नामन्त्रसिद्धं तस्य न किञ्चिदपि विद्यते विना जपसिद्धते सर्वजनादिकं सम्राट् लोके शङ्कमिमं हर कित्तानियन्त्रयामास सर्वमेव वेदं स्य। शुभम स्वस्तं वचनकस्तु तद्गुच्छं सकार च सापप्नोति सुपुण्यं तां जतावन्यन्त्रं सोऽभिकेवमति सर्वणं श्रेय किष्टं वा चोद्दशम् अष्टमं वा समाहित ददातिपतिकिन्नादिनादुषप्रसिद्ध ईतरूपेण किलेन महादिवकिलगतं यो निष्कायलानां विदालिङ्गं यावत् नित्यय सा सिद्ध सागण सहत गन्धर्व जायते धर्मं न च बाटवं तस्य भयं कापि न जायते नावमित्वासं जाति नीते च मोक्षमप्लयत् ज्ञातवार्वकुर्वेत भगवन्मनमिन स्वाति तत ज्ञातवशमनेकं पार्वतीबुधे समज्ञादि च यत्किञ्चित् दृश्यते लोलाञ्जने तत्सर्वं तत्प्रसादेन तेन जिपमिदं स्वादा शनस्ते जिपमानस्मिने स्तुति सपुत्रच्यगे भवत भक्षणानि तत् पार्वतत् औषधं तत्प्रसादेन सौभाग्य आरोग्यमेव च शत्रुहानि परोमोक्ष ईस्तुयत सारं किञ्जने चनिगं विदुरपि ये स्वशतं नर हृदं कामवं नदिशिति सदा वशत् आग्रतहोमादकीतं कीलकवरणं निष्क्लिञ्च तथा कितपटितं समायते इति क्लिकस्थम्। ओम नमः चण्डिकाय चण्डिकाय नमः। ओम हरि ओम तत्सत् ओम हरि ओम तत्सत् ओम अतोधिकवच वर्मादिष्णुष्टुपछन्द महिष्यमर्दन देवता देवतं च विनगो ओम कालीनन्दनिपुङ्गसत्पदमुजमिश्रं काञ्चीरत्नदुकुलहारललितं नीलं तिनुज्जलं शूलदस्रशास्त्रमण्डित भुजमुद्वत्सविनस्तनम् आबद्धमित्रश्रितं मुकुटं वन्दे महेशो प्रियाम्। ओम नमः चण्डिकाय नमः। ओम नमः चण्डिकाय नमः। मार्कण्डेयोवाच यद्विजं परमं लोके सर्वारक्षाकरं धीनं यन्न कस्याचिदगितं तस्मै ब्रूहितम। ब्रह्मवाच अस्ति गुह्यतमं विप्रः सर्वभूतमकारकं देवासु कवचं पुण्यं तस्येनुष्य महामुनि। प्रथमं शैलपुत्री द्वितीयं ब्रह्मचारिणी तृतीयं चण्डगणितकुस्मरणं चतुर्थं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालत्रिजि महागणितष्टमं नवमं सिद्धार्थे नवोदयमुक्तिता उक्तानि ब्रह्मण महात्मना अग्निना दुर्जमानस्य शत्रुमित्यकरणे भीषमे दुर्गमे चैव एव यत्र न तेषां जायते किञ्चित् शुभं रणसङ्कटे आपदं न च शान्ति सुखदो भयङ्करीं जस्तु व्यक्तस्थिता नित्यं तेषामिति प्रजायते पेतसस्य चामुण्डा बाराय महिषासुर वन्दिगाज समारुह वैष्णवी गरुषण नारसिंह महाबिरजा शिवदूति महाबला माहेश्वरी विशारुरा शिखि भावना ब्राह्म्य हंस समारुरा सर्वाभरण भूषिता लक्ष्मी पद्मासन देवी पद्मस्तोरिप्रिया क्षेत्रधरा देवी श्रीविषमाण इत्यत्तमाते सर्वा सर्वযোগ সমন্বিতা নানাবরণ সবাদ্য নানা পদ্মশোভিতা শ্রেষ্ঠ মুক্তি সর্বাতিপহার লম্বিভি ইন্দ্র নীলস্মানীলে ভদ্রাগ সুশোভনে দৃশ্যন্তে রথমারুরা দেবক্রোধ সমাগলা শঙ্কং চক্রং গদাং শক্তিং হলঞ্চ মুসলায়দম কেটং তমনচৈব পশ্যং পার্শ্বমেব চ কুন্দয়ন্তস্তু কর্গঞ্চ সাঙ্গায়তনত্বম দিতালং দেহনাশয় ভক্তানাং वया च दरायन्तो दानितं देवतं हितैव। नमस्त्रुदेवः रुद्देवः गुरुपराक्रमे महाबले महेशाय महाविनश्री त्रैमं देवी दुष्प्रेक्ष शत्रं प्रवर्धिनि वाचं रक्कदु मान्द्रयोग्नेजमुग्निदेवता दक्त्रिचवारायणं कर्गधानि पुतिचं वारुणि रक्कद् वायुवं वायुदेवता उदिचं दिशि कोवेरि वैशां शूलानि उद्दं ब्राह्मी च मं रक्के शतपुष्टवि तथा एवं दशदिश रक्के चामुण्डशवाहन जयामकृतपाति बीजयतिष्ठदो उजित पम्पश्यतु चक्किन च व्रजिता शिकां मेदोतिनि रक्के धूमोद्य व्यवस्थिता मालाधारि ललाट च भ्रूभमध्ये चषिणि नेत्रोयो चित्तनेत्र च चमण्डतु वासुके शङ्कीर चक्षुद सुतद्रवासिनि कोपोलकालिकरक्कद् कर्णमूले च शङ्करी नासिकां सुगन्धते उत्तृश च चर्चिका अधरे चमचिका जिह्वाय ददादु रक्कदु कुमारी कण्वे चण्डिका गणिकां चित्रकण्ड च महोच तालुके कमकाचितं रक्कत् वासुं सर्वमङ्गला ग्रीव्यां भद्रकाली च विष्णुधुरन्धरी नीलग्रीव वैकुण्ठ नलिकं नलकुबेरी कर्गधानि सदा नकानुशुष्यरक्नेश्वरी रस्तन रक्ष महादेवी मनुष्य विलासिनी हृदये ललिता देवी उदरे सुलदानि नावोच कामिरकत गुज्जं गुज्जेश्वरी तथा मेरु रक्कतु दुर्गन्धा पायमें गुज्जवासिनी कच्चं भवति रक्कदुरुमे वेगवाहन जंगे महाबल रक्क जनन वन्दनज्ञ गोलबारणासिकी चवादुष चकोशिकी पदाङ्गुलचिद्रे। তলক পাতাল ভাসিনী নকাং দশকরাণী রুমুকবাণী কুমারী তচং যোগেশ্বরী তথা রক্তবংশ বসামর্যা অস্থি মেধে ভারতী অত্রাণী কাল ত্রিমুখেশ্বরী পদ্মাবতী পদ্মকোশ চতুর্মস্তদা জলামুখী নকজলাবিদেশু ক্রাং ব্রহ্মাণি রক্ষণ তদা অহংকার মনো বুদ্ধিং রক্ষণ প্রাণা প্রাণতত বেণুমুদনঞ্চ শমনকম ভজস্তু মে রক্ষ পালাঙ্কুলেশমুনা রসে রূপে চ গন্ধে চ শব্দেশ্বর যোগিনী সত্যং রক্ষণায় সদা আয়ুরক্ষতু বারাহি ধর্মকতু বৈষ্ণবী যশ কিঞ্চি লক্ষিঞ্চু সদা রক্ষতু পার্বতী গত্তমিন্দানি মে পশু রক্ষিষ্ঠনিকা উতাক্ষ মহালক্ষ্মী বাহ্য রক্ষতু ভৈরবী ধনুষ্যে ধনং রক্ষত কুমারী কিং দদা মার্গং রক্ষত বিজয় শক্তি স্থিতা রক্ষৈনঞ্চেত স্থানং অজিং কবজতু তৎসর্বং রক্ষমে দেবী দুর্গানি সর্বাকর্ণং কবজং সর্বদা জগৎ ইদং রহস্যং বিপ্রস্য ভক্তদময়দিদম দেবাচু কবচন নৈব রক্ষিতুষুদে পাদমেকং নাগচ্ছ যদিশ্চ ভক্তনং কবচাবৃত নিত্যং यात्र प्रतिष्ठते तत्र ततवराव सद्विषे सर्वकालिक इयं चिन्तित कामं तं प्रताप निलय परमशुद्धलप्त विकल्पवान् निर्भय जायते मुद्द संग्रमण समराजित तिलक च भवतु पूज्य कामति भुवान् इदं तु देव कवचं देवनं दुर्लभम् ये वरत्प्रयतो नित्यं त्रिशुद्धं दयानितं दिव्यशवतिशत्रुलकचापराजित जीवेत पशुसं शामग्रमवत विवर्जित न स्वान्ति वेदे सर्वे लूतविश्रुते स्तवं यं वापि कृत्रिमं वापि यद्दिशम् अविचराणि सर्वाणि मन्त्रजन्तानि भूतले भूतारा उचारा क्षेत्र च मूलदेवते सदा सहजाकुलनागडाकिनी तथा अन्तरिक्षचारा गोरडगं च महारवा गहभूतविशाच च जङ्गगन्धर्व राक्षसा ब्रह्मराकोशब्दस्थलक्षुणविरुधे न स्वान्ति मानोति जशो तद्वा सदा भक्त कावजं कावजमुने जवे सप्तशोति चण्डी गीता कवजमदित विघ्न भवद सिद्धि चण्डी जपसद्भव जावत् कुण्डलं दत्ते शाशुलिपणकालं दविष्टति सन्तति ध्यान्तपरं स्थानं यस्सुरदुर्लभं तत्र गच्छति वक्षपुनः लभते परं स्थानं शिवं शमनमिद ओम जग तत्प्रसादमहर्षि ओम नमो चंडिकाय नमो चंडिकाय नमो चंडिकाय नमो चंडिकाय नमः। ओम हरि ओम तत्सत् ओम हरि ओम तत्सत् ओम नमो चंडिकाय नमः ओम नमो चंडिकाय नमो चंडिकाय नमः ओम नारायणे नमः ओम नरोत्तमाय नमः देव्ये नमः सरस्वती नमः व्यासाय नमः ब्रह्मणे नमः ओम ब्रह्मणे नमः ओम नारायण नमस्कृतं चेतं देवीं सरस्वतीं ततो जयमुदीरयेत्। ओम कर्गं चक्रग्रेषु चापपुरिघानुशूलं भूषणं शिरा सङ्गं सन्ददेतिं करस्तनयनं सर्वाङ्गभूषवृतां नीलाश्वदूतिमाश्व पाददशं शैव महाकालिकं जामश्रयन्त हर कमलजन्तं मधुं कैटवम् ओम मध्यम च विष्णु महालोके देवदष्टिं चन्द्रशाकपुरुषोक्ति बीजं वायुसं चतुर्वेद सर्वं महालोके विततं जवनुग ओम महालोके ओम अग्रस्राग पुरुषुङ्गदेशु कुलेश अं पद्मं धनुकुनिकं नन्नं शब्देन च जन्मचलजं कण्ठसर्वाजनं शृणुभाषितुष्टं च ददति हस्तवशनं चैव सर्वमुद्रमं महासस्सुध्यानम् ओम घण्टाशूल हलानि शङ्ख चक्रमूषले शङ्खभूषले चक्रं धनुसायकं हस्तजं करास्तजुलेशं मातरभूतं महा गुरुवातशशितमनोच्चादितादिनम् ओम नमो चंडिकाय नमः। जय माँ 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 ओम हरि ओम तत्सत् ओम नमो चंडिकाय नमः ओम नमो चंडिकाय नमः ओम पद्मधाय मधुकरवदा ओम सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायण नमस्ते देहि सौभाग्यमार्गं देहि देवी परमां सुखं रूपं देहि जयं देहि जश देहि दिश जहि ओम सृष्टि स्थिति विनाशनं शक्तिभूति सनातनी गुणाश्रय गुणमयी नारायण नमस्ते शरणागत धीरात्म परित्राणवरेण सर्वेश्वरे हरे देवी नारायण नमस्ते ओम तत्सत् मार्कण्डेय वाच। ओम शार्वणि सूर्यतनयो योमनुकृतस्थं निशामयतोत्पत्तिं विस्तारगतं मम महामायनुभावेन जता वनान्तरदेव सर्वमहाभाग शार्वणिस्तुनयरावे शार्चि सन्ते पूर्वं चित्रवंशोद्भव सुरतनाम राजभूत समस्तगिरिमण्डले तस्य फलते सम्मुख प्रजापुत्रनिवर्षण बहु शत्रु वपुवा कुलाविदिं सदा तस्य विरोध युद्धमति प्रबलदण्डिन् निन्नरविशत्रुयुधे कुलाविदिं ततो शब्रुमायातो नियुद्धशभवत् आक्रान्त महाभागस्तविदता बबलारिवि अमात्तबले विदुष्टे दुर्बलस्य दुरात्मे कोशबलाञ्च प्रीतं तत्र विसवृतता तत् मृगयाभेजनश्यामसबोधि एकाकी हयमार्ज जगां गहनभवनं स ततस्रामसद्राक्षिधीजवज्रसमेतज वशान्त शब्दकीनं मुनिष्यवशविदं तस्तु कञ्चित् सकालञ्च मुनितर सत्कृत वितच्यते विचरं मुनिरसमे सो चिन्तयत तत्र मम अत्र कृष्णचेतन मत्पूर्वे बलं पूर्वं मायाहीनं पुरं हितं मद्वृत्ते हस्त्रस्य धृत्ते धर्मत बाल्यते न वा न जाने सप्रदान मे सुरोहस्ति सदा मद् मम परिवशं जातो कान भोगानुलभस्पदे ए ममानुगता नित्यं प्रसादितनुभजने अनुवृत्तिं ध्रुवं हृद कुर्वन्तन्न महिवृताम् आशायमागयवेश्वलस्ते कुद्भक्तिं शतं वयं सञ्चित दुःखेन कयं गोकोशगं स्वाति एतच्चन्नं शतं चिदेवशवर्ति तत्र विव्याश्रमाभ्यासे पुष्यमेकं दृश्यास्वः सा विशतन कस्तुं मोहे चकमत्रमात्रका शशोकैव कस्मात् दुर्मानैव लक्ष्ये इत्तकोन्नवचस्त भूत प्रणयदितम् उत्वाच शतं वृष्यवस्त्राय प्रणमृतं वृष्यवाच समाधीनां वृष्यः मुत्प्रपन्नदनिरङ्कुले पुत्राधार्यस्त्रस्य धनुवाच साधुभिः नीनिच धनुद्धारे पुत्रादाय वेदनं मानमेगतदुक्षे न्यस्ताप्स्यबन्धुभिः स्वयं न वेद्दि पुत्राङ्कुशलकुशलत्वं प्रभृतिञ्च शतनं च धनाञ्च संसिदा किन्नु तेषां गृहे केमं केमं किन्नु समृद्धं कदन्ति किन्नु सद्वृत्त ध्रुविद्या किन्नु मे सुधा। राजुवाच जनिष्ठ बौलब्धपुत्रदारादिविधोयिनि तेषु किं भवतु स्नेहो मनुदान्ति मानसं। विश्ववाच एवमेतोच्चता प्राहु भवान् वच किं करोमि तं मम निष्ठुरतां मन जोषन्तजवित्यस्त्रं धोनुलुद्ध निरकृत उतिशग्रहाद्यहादित्यशिवे मन किम तन्नापि जनामि जानो विमहामते यत् प्रेम प्रवणं चित्तं विघ्नस्य बन्धुषा तेषां कृते मे निःश्वास द्रुमश्चायते करोमि किं यन्न मनस्तेषु प्रीतिषु निष्ठुरं। मार्कण्डेयवाच ततस्तुतसहित विप्र तां मुनिं समुस्थितो समाधिनामुष्याहसु स च पार्थिवसत्तं कितातु तो जत न्यायं जिताहनं तेन संविदम् उपविष्टकथा काचिच्चकृतविश्वपार्थिव। राजुवाच भागमस्तमहं वष्टुविचाकमेकं वदिष्यतद् दुःखाय यन्यमनेश स चित्ताय ततानं तां विना ममत्तं मम राज्यशु राज्यांशेष कीलेशवि जनतोऽपि जदाग्रस्य किमतनानि सत्तम् अयं च निकृन्द पुत्रधारिवृत सजेन स च सन्तक्तेषु हादितपदे एवमेष तदाञ्च दावतं दुक्षित दृष्टो दशो विषये मम तत्कृष्टमानसो तत्केर्तु महाभागो युन्नः विज्ञानरोपि मम स्व च विश्वहाविकन्दशमुरता दृश्येरुवाच ज्ञानमसि समस्तस्य जन्तुविषयगोचरे विषयाच महाभाग याति स्वेवं पृथक् धीबन्धप्राणिनो केचिदसबन्धसमरे केचिदिवा तथा रात्रपाणिस्तुल्यदृष्टाय ज्ञानिन मणिजाशतं किन्तु तेन हि केवलं यतो हि ज्ञानिनो सर्वे पशु पक्षिमृगादय ज्ञानं च तस्मै श्वानं चस्तेषं मृगपक्षिणां निशाञ्चयं तुल्यमनतत्वय ज्ञानो विशति विशालं पादगाञ्चावचञ्चुषु को न मोक्षितं हादपिटमानुदा अनुशामनिजविलास लोभात्मकरणं तथावि महावतावर्त्य महोवर्त्य निपातित महामाय प्रपन्नसंस्काराणि तन्नात्र विस्मय कार्यो युगनित जगत्पदे महामाया हारच्युत्य सर्वहत जगत ज्ञानभविष्यतां देववतिः सा बलाद् महाय महाय वृज्यते तया विशुद्ध विश्वं जगदेशराचनं शस्य प्रसन्नव्रतं नीनं भवति मुक्ताय सा विद्या परमा मुक्त हेतुभूत सनातनी संसारबन्धेति च शैव सर्वेश्वरी। राजुवाच भगवान् का हि सा देवी महावैद्यं भवान् ब्रवति का तमुत्पन्ना सा कर्मचेच्च किं बीज यस्य भवा सा देवी यस्पर्वयद्भवा तत्सर्वं सत्विच्छामि तत्तो ब्रह्मिदं वर। ऋषिर्वाच नित्यवसा जगन्मितया सर्वविदं ततं तथापि तत्समुर्वतिभूर्दश्रूयतं मम देवानां कार्यसिद्धतमाविवर्तियासायद लोके सा नित्यमुदयते जोगिनिदं यदा विष्णु जगत्कार्ण विक्रते अस्ति च समजं कल्पते भगवान् प्रभु तदा दावसुर घोरविख्यतो मधुकैटवः विष्णु कर्णमलद्भवं हं ब्रह्माणमुद्धोते सन्नाभिकमले विष्णु स्थित ब्रह्म प्रजापति दृष्ट तपसोर चक्र प्रभृतिश जनार्दनं तुष्टाव जगनिद्रां तामक्रयति स्थित विवर्धनय हरिहरिनत्र कितलयनं विश्वशोरिं जगदात्रिं स्थिति संहारकारिणीं इदं भगवतीं विष्णुतो तज प्रभु ब्रह्मो युवाच तं स्वाहा तं स्वादा तं हि वश्यात्मिका सुदातमक्रनित्य त्रिदमत्रात्मिके स्थिता अद्यमात्रा स्थिता नीता यार्ज विशत तमेव ईशां तं सावित्री तं देवी जननी बला तैव तत्सर्वं ते तत्सिज जगद ते पाल्यते देवी तव स्वान्ते सर्वदा विशिष्टो सृष्टिरूपा तं स्थिरच पालने तथा संहृतिरूपान्ते जगतस्य जगन्मये महाविद्या महामाया महामेधा महास्थिति महामोहा च भवति महादेव महाशय भक्तिञ्च सर्वस्व गोत्र विवाहिनी कालरात्रि महारात्रि महोरात्रि च दारुणा तां स्त्रीश्वरी त्रां ऋस्तकलक्षणा लज्जा प्रतिष्ठता तुष्टिस्तं शान्ति कान्तिरेव च कुर्गिनी शूलिनी गोरा गोदिनी चक्रिणी तथा शङ्किनी चाभिनिवान मुष्टि मुरुगायदा सोमत्राशिजो सोम सुन्दरी परापरणां परामात्मे परमेश्वरी यस्किञ्चित् कच्चित् वस्तु शशत् भग्नात्मिके तस्य सर्वे या स्वक्ति सा तं किं स्तुते तदा या त्वया जगतस्था जगत्पतति या जगत सोह विनिद्रावशं नीत कस्तं स्तुमहेश्वर विष्णुशरीरग्रहणं विशालमेव च कार्यतस्ते जतहस्तं कायस्तदं शक्तिमानो भवेत् सत्तमीतं प्रभावे शोयिरुदारद्रविसंस्थिता मोहयतो दुरादर्शविदशुरो मधुकैटव प्रबदं च जगत्स्वामी नियतामुच्यते लोगो उदोच्चक्रितमस्य हन्तु मे महाशुर श्रीवाच एवं स्तुता तदा देवी तामसी तत्र वेदशा विष्णुपवर्धनतयो निहन्तं मधुकैटव नेत्राशनसिकबाहु हृदय विस्तृश निर्गम दर्शने तस्तो ब्रह्मणो व्यक्त जन्मान् ऊतन्तो च जगन्नाथो स्त्रियमुक्त जनार्दन एकन्न हि शयन तत शतदृश्य चतो मधुकैटव दूनात्मनवति बीजवराक्रमे क्रोधरक्तृष्णावस्तुं ब्रह्मानं जगत्तवे समूताय ततस्तुभां ईदे भगवान् हरि पञ्चमशस्त्राणि बहुब्रहणविभो तावपोतिवलनाथ महामाया विमो नमो चण्डिकाय नमो चण्डिकाय नमः ओम नमो चण्डिकाय नमो नमो चण्डिकाय नमः ओम नमो चण्डिकाय नमः ओम सिद्धाय महिषासुरवध ऋषिर्वाच निहन्यमानं तस्सन्नमूलकमहासुर शनानि चिक्षुरकुपाद यो योद्धमतमं सदेवीं सर्वस्व ब्रह्मस्य समरसुर यथा मेरुगिरे शृङ्गं त्रोयवर्षणतो यद तस्य चित्त ततो देवी लयत शरत्करान् यगानुत्तरगान् बाणयस्त्रं च वाजिनां चिच्चेद च दोनुसिद्धा ददान्ति समर्चितं विवेद च विगतेषु चिन्नधनवासुगे स चिन्नधन विरते हतस्वातसारति उपधावतं देवीं कर्गचर्म सिंहमात्कर्गण तिङ्गधानमुद्रे अजुगान भूजस्य देवीं पुति भगवान् तस्य करेगा भूजं पालनिबन्धन ततो जग्रह शूलं स कोपादोर्णलोचन चिकेश ततस्तं वद्यकालं महासुर जजलमानं तजोऽपि रोऽपि बिम्बरात् दृष्टा तदा वत्सलं देवी शूलवञ्चदा तच्चूलं शततेन नीतं ओम नमो चण्डिकाय नमो चण्डिकाय नमः चतुर्धाय ऋषिर्वाच शक्रादेशुरगणः ततमीदं जगाततशक्ता विश्वदेवगणशक्ति सुमुहूर्ता तामिंगमुकुलदेवस्य पूज्यां भुक्ता न तस्मै विदधातु सुवानि सानो विश्वप्रभमतलं भगवनस्तो ब्रह्माहरच्च नहि वक्तुमलं बलं च सा चण्डिकाले जगतः परिपालने नशाय चाशुभवशमतिं करोतु जा श्री स्वयं सुकृतरं भवनेस्मि पात्मनकृतिं देशबुद्धि सदा शतं कुलजन भविष्य लज्जा तां तं न तस्मै परिपालयति विश्वं किं ब्रह्मा नाम तवो रूपवञ्चितमेतत् विज्जाति विज्जात मासुरक्राय भूरि। किञ्चावेषु चरितानि तवातीयानि सर्वेषु देवासुरदेवागणदिकेषु हेतु समस्त जगदां त्रिगुणाश्विदोषे न ग्रायसे हरिहरादिवेरपेरा सर्वाश्रय क्लिमेदं जगदं सुभूत मद्वाकृतिः परमा पोक्तिस्तमद्य विश्वा समस्त सुरता सोमुदीरणेन तृप्तिं प्रयाति सकलेषु मुखे मुखेषु देवी स्वाहा स्वाहा शिव गणस्य च तृप्तिः रचाशतावत एव जन स्वादश या मुक्तिहेतुरविचिन्त महाव्रत च दाशदशूरे तन्त्र तत्त्वसारे मोक्कादेवी मुनिवेशरस्तमस्तोषे दासी सा भगवती परमदेवी शब्दात्मकस्तु मोद गीतरम्म पदपाठ पाठवदच्च सन्नां देवी त्वयि भगवती भवभवनाय वाच्या च सर्वा जगतं परिमाते हन्ति मेदासी देवी वीदितग्रशास्त्रसारा दुर्गासी दुर्ग भवसागरनो संग श्रीह इत्यादि भाषा गौरी तमेव शुचिमौलिकविशिष्टा ईश्वत महासाहसमलं परिपूर्ण चन्द्रं विभिन्नकारि कनकत कान्तिकान्तम् तद्परितमातृसत्तामि भक्तं विलोकमय सहसा महिषासुरेण तृष्टा तु देवी कुपितं भ्रीकुटिकराल मुद्दा च संक्षदृश्य करुजते हि कुबिकतान्तदर्शन देवी प्रसिद्ध परमा भवति भवाय श्रद्धावनिशे कुभवति कुलानि विज्ञातमेत ध्रुवे यतस्तमेत नियनं बलं सुविपुलं महिषासुर ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सिद्धर्मवर्ग धनास्ति एव निवृत्तात्मजवित्तधारा येषां सदबोधाय भवति प्रसन्ना धर्माणि देवी सकलानि कर्म नेताद्वीतपदिनं सुक्रेति करोति स्वर्गं प्रयाति च ततो भवति प्रसाद लोकत्र विपुलया देवी तेनः दुर्गे सीता हरसि भीतिमशस्तो चेतमोतिमतिं शुभं ददासि दायित्वहारिणिका ददन्न सर्वकारणकरणेषु दत्तचित्ता एव सुखं तत्त्वते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममित्तुमद्विगम्म दिव्यं प्रयान्तु मतयति नूनमोहितार विनंसि देवी दृष्टवकिन्न भवति वकरोति स्म सर्वासुरारानुष्योति यत्मनुषुमनुस्तं लोकान् प्रयान्तु रिपवहोऽपि शस्त्रकृता एतं मोति भवति तेषोऽपि एहोति साध्य कार्गप्रमाणिकर विस्फुरणस्तगृहे शूलाग्रकाति निवहनद्विषसुराणां न गता विलयं मंशुमोदिन्दुगण्डा जयन्ननं तव विलयं तदेतत् दुर्विद्यविद्यप्रशमाशानं तव देवीं शीलं रूपं तदविचिन्त्रं तव तिलमने विज्ञाञ्च अनन्त देवरत्नं वरिष्वभिकृतदायतं केनोपमा भवतु तेषु पराक्रमस्य रूपञ्च शत्रुवैकजाति हारिकुत्र चित्रे कृपा समिष्टता च दृष्टा तज्जैव देवी वरदे भुवनत्रुहवि लोकत्रय लोकतवेदक्लां त्रातं तया समरमुद्भनित विहता नीताद्दिवं रिपुगण वयमपवस्त मस्माकं नाद सुरारिभावं नमस्ते शूलेन पाहिनो देवी पाहि कर्गण चम्मिके घण्टासनेन न पाहि चप्पाचीनेन स्वनच्च रच्चं रक्को प्रतिचञ्च रक्षचण्डिके रक्ष दक्षिणे ब्राह्मणत्वसुरेषु उत्तसन्ततेश्वरि सम्मानि यानि रूपाणि त्रिलोक्यविचरन्ति ते यानि च तत् गुणानि तोरकांस्ततभुवं कर्गशूलगदादीनि यानि च स्नेतम्बिके करपल्लवसङ्गिनि तिरस्मन सर्वदा ऋषिर्वाच एवं सुधा सुरदेव कुशवन्दमनुद्भवे अर्चिता जगदं दात्री तदा गन्धानुलेपने भक्ता समस्तिस्ति दुवस्तदुविधा प्राहो प्रसाद सुमुखी नमस्कार प्रणोदन शूरान् देवोवाच बृहतां त्रिदश सर्वे जदस् अंचितं ददामहवति प्रीत हेस्तु विष्णुजिता देवोवाच ओ भगवत्यकृतं सर्वं न किञ्च पश्यति यदं निहत शत्रुसंशासुरा। यदि पापि वारो यस्पतंगास्मं महेश्वरी संस्थित संस्थित तं नो हिंसेत प्रमादो यच्च मत्तो स्तुरिस्तं स्तुष्णमानायने तस्य वित्त बीव धनदाय सम्पदं वीदस्म स्वर्ण तं भवेत सर्वदम्बिके ऋषिरुवाच इति प्रसादिता देवजागदाप्यतत्मन तदाप्ता भद्रकाली भुवन्तहितनिप इदत्कथितं भुवाशभूतशयतपरा देवी देवश्रीव जगत्त्रयितुषिणे पुनश्च गुरुदेह सा सद्भवदजतभवद् वदाय दुष्टदित्तानं तथा सुमनिसंमय रक्षणाय च लोकानां देवानुमुखानि तस्मै मया कितं यदावत् कथयमे ओम ओम नमो चंडिकाय नमो नमो चंडिकाय नमः। ओम नमो चंडिकाय नमः ओम नमो चंडिकाय नमः ओम नमो चंडिकाय नमः। ओम ब्रह्म प्रणव ब्रह्म होबि ब्रह्मणा ब्रह्मण होताम ब्रह्मैवो तेन मन्तव्य ब्रह्म गर्भ समाधिना। ओम नमो चंडिकाय नमः। श्रीरुवाच पुरा मनुष्यं मामसुरवं शुचिपदे त्रिलोकं यज्ञवगाच प्रीतमदलस्वत् तमेव सूज्यतं तद्वधिकारं तद्दोनं को ब्रह्मचयं च चक्रान्ते पुरुष च तावेव च चक्रोतु पुण्यकर्म च ततो देवाभिनिदुता भ्रष्टराज्य पराजिता इताधिकशस्त्रशस्तमं सर्वे निरक्षिता महासुरपङ्क्तं देवी सांस्कृतपराजितं तस्माकं वरो दत्ता जता पश्युचिता किल भवतं न शिष्यामि तत्करत् परमोद इति कित्तमोतिं देव भवन्तु नगशरं जगन्मत्तो तद्देवी विष्णुमायं प्रतिष्ठव देवे उवाच। ओम नमो देवे महादेवे शिवाय सततं नमः नमे भक्तिबुद्धाय नियतप्रतस्त्रनमः रुद्राय नमः ताय गजदत्त नमः नमः चष्टाय चन्द्रमुखाय सततं नमः कल्याणे प्रतापविद्ये सिद्धे कुर्मे नमः नमः नैरत्तभ्रूतं लक्ष्मी सर्वनते नमः नमः दुर्गाय दुर्पराय शराय सर्वकारिणे कैतो तत्वृक्षाय दुम्नाय सततं नमः उति सुमातिरुद्धाय तस्यै नमः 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 जगत्त्रय दिव्यकीर्ति नमः नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु चैतन्य विधीयते नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु कुदारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु तिष्ठारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु सीतिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्ते श्री नमस्ते श्री नमस्ते श्री नमो नमः इन्द्रियाणामधिदस्ति भूतर्षुजा भूतेषु सन्तुष्य भक्तिदेव्य नमो नमः चीतिरूपेण चास्थित भक्तिस्ते जगदा नमस्ते श्री नमस्ते श्री नमस्ते श्री। श्रवण स्तुतासुर पूर्वमे संश्रया दासुरनिषेविता करोतु सा न शुभे दृश्यते शुभानि उद्यानभिन्दचावद जा समृत जगदत्तापिते तस्मादिवेश चाससीतत्कर्महुतेन सर्वावधमुक्ते बीनमुक्तिनि ऋषिर्वाच एवं श्रीतान् देवनं तत्पार्वती स्नातुमेव त्रिजन्निबन्धन शाब्रवित्तान् सुरान् सुब्रते तत्र का शरीरकोशस्य समुद्भूतव्यविच्छेद चस्तं मावदति क्रियते शुभनिवृत्तिराकृते देवे समते समरे शिष्मणपराजिते सूर्यप्रसादयश्च पार्वत्यादिसिद्धमिगा कुशिकिति समस्तेषु तथोलोकेषु गीयते तस्यां निगते तु तिष्ठापसामि पार्वती कालिकेति समख्याता हिमाचलकृताश्रया ततोऽहम्बिकां रूपपरं रूपं विमानं सुभरं ददर्श चण्डे मुण्डच वृत्तसुमनसमय तद्वं शुम्भाय चक्रेतस्ति सुमनहरा कपास्ति महाराजो वासन्तिमाचलं नैव तद्वेकचित् ध्रुवं दृष्टं केनचित् यातं कपशदेवी गृहातं च शिवश्वरा स्थिरत्नमुत्तमुखि दस्वान्ति दिश दिशा सातिष्ठति तां भवदिष्टो हरि यानि रत्नानि मणिगदधिष्णु तलिकेतु समस्तं सप्रदं मध्य गृहे यावत् समानित गाजरद पुरन्दरद परिजात तरुचयं तत्स्रावस्रवहाय विवानहंसजं संयुक्त प्रतिष्ठितहग्ने रत्नभूतविहारिदं जरायसीदवतसद्वं विदिरेश महाबुद्ध समानित रस्वान् किञ्चित् तदोच्चाब्दे मालां लारमगजम् अत्रान्ते वरुणं गेहेन स्रवतिष्ठति तदयं चन्द्रवर जापुरस्य प्रजापति मीतोरुत्क्रान्तिदा नामशुक्तिशतयारिदा पाशशुलदिश्य भ्रातुस्तवपरिगृहे विश्वं समस्तरात्रजासे बन्निरोपिता ददो तुभ्यमंशवासे एवं गतन्द्ररत्नानि समस्त्रेतानि ते स्थिरत्ने सकल्यानि तया कस्मन् विद्यते विशिर्वाच विस्म्याति वच सुम्म स तदा चण्डमण्डय प्रेषयामासु सुग्रीवं दूतं देवमहाशूरम् इति चेति च वक्तव्य सा गतं सर्वं यदा चेति सम्प्रीता तथा कार्यं तया लोको सा तत्र गत्ता यत्र शैलदृशजीवने सा देवी तं तथा प्राहो शूलकुमुद्वेग्या दूतवाच देवी दतिश्वरे सुबलस्त्र परमेश्वर दूतेऽहं प्रेषिस्त्र तस्य काशमहिमागत अव्यक्तहं सर्वासु यस्दा देवजनिषु नित्याते किल दत्तानि सजनः स्मृतद् मम तैलक्कमखिलं मम देवभूषणुग जग्गभागानहं सर्वानुपश्यामि त्रिलोकवरदानि मम वशन्निश्रित तथैव गजन्दानि हत्तदेवेन्द्रवाहन किरीटं मातनुदमश्वं ममारे उच्चसर्वसङ्गं तत्त्वनिवृत्ति समर्पितं यानि चण्डानि देवेषु गन्धर्वजुगरेषु च रत्नबुधानि तानि मज्जैव शवने स्थिरतभूतं तं देवी लोके मुन्नमोहि वयं सा तस्मान् जातु रत्नभुज वयं वाग्मवाजं वापि निःशुभमूरविक्रमं भजतं च जलाङ्गे रत्नबुधवजद परमशुद्धलपविजद मत्परिग्रहतात् एतत् बुद्धसमालच मत्परिग्रहतं व्रज ऋषिर्वाच इतक्तसातदा देवी गजरान्ति स्म जग दुर्गा भवति यदा यदं याजद देववाच दयानाथ मिथ्याकिजकसदिदं तिलकादिवत सुमनुष्यमद चादृश किरुत्तति यत्प्रतिघातं मिथ्या तत्कियतकातं स्वेतमलबुद्धिजात प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दपं व्यपहोति स्वयं मे प्रतिबलो लोके समवत स्वाति तदा गच्छतो सुप्रहत्रो शिष्म महासुर मां जित्ता किंकिनात्रो पानि नातु मेलगो दुतवाच अवलिप्तासि वैभवं तं देवी बृहमग्रद त्रिलोककापमातिष्ठविशुम्भशुम्भय स्वामी दत्तालं सर्वे तिष्ठन्ति सम्मुखदेवी किं पुनस्थितमेका इन्द्राद्यसकदाभास्त्रियं संयुगे समाधिनगदेशे स्थिवशि सम्मुखं शान्तं गच्छ वयवक्तामस्यं शुम्भशुम्भय केशाकसंस्कृतगुरुमा माघविश्वासि देववाच एवमेतत्र शुम्भ निःशुभ जातिवीर्यमान किं करोमि प्रतिगमे ईदनचित बुरा शतं गच्छ मयं ते जगत् सर्वमदितो तदा चक्षुषुन्द्राय साचयुक्तं। ॐ नमो चण्डिकाय नमः। ॐ नमो चण्डिकाय नमः। ऋषिर्वाच पिताखन्नवच देव साधुतावश्य पुरित समातिष्ठ समागम दत्तराय विस्तात्। तत्कन्या शक्रोदप्राह दत्तनामधीयोऽपि धूम्रलोचनं हे धूम्रलोचन तं शून्य परिवार तमाने अवलब्धस्थं केशवविहकुलां तात्परित्राण कोच्चिदे यादि उत्तिष्ठवरे साहतमोहर भावि যক্ষগন্ধর্বেব বা শিরবাচ তেনাকস্য শীঘ্রং সদত্ত দুপ্রচনে বিদ্যাশ্রেষ্ঠা ভূদং ইয় সাদৃষ্টাতং তত দেবীং তুইনাচল সংস্থিতাম জগদাচ প্রজাহিতে মূল সম্মনি সম্ময়া তাচাত্তাদো ভবতি মূলতদ্রস্বাদি ততো বলাশুন কেশক্ষ বিহলম দেববাচ দত্ত শরণ বহিত বলবান বল সমৃদ্ধে বলন্বাসিমাভিতং তত কিং তে পরমহম শিরবাচ ইত্যুক্তং শোভদাবৎ তামসদুলোচন হুঙ্কারবতং বস্বশাস্ত্রকারাত্মিকা তথা অত কুদ্দং মহাসিন্নম সুরানন্তমিক ভবস্য সায়ক্লেস্ত্রিক্ষ্ণং শক্তিবর্ষাদি ততো দ্বিতষড়কবাদ কীর্তনাদক সুগর্বম উপাত শোষণায়ং সিংহ দিব্যাস বাহন কাচিৎ কর মহারণ দত্তানশন চাবরণ আক্রান্ত চাদরণ জাগন সুমহসন কৃষাঞ্জি প্রেমাস নৈকে কুষ্ঠানে কেশ তথা তল বাহন শ্রাংশিত মানবিতক বিচ্ছিন্ন বাহুশীর্ষ কিতাস্তরে ভবচরিতং কুষ্ঠাদন্যসংতুত কেশর কনে তদ বলং সর্বং কায়ং হিতং মহাত্মনা তেন কেশর দেব বাহনে নাতি গতি গমনা শ্রুতা সমস্বরং দেব্বাণিদং ধূম্রলোচনম বলং চক্রৈদং কিস্তং দেবী কেশরীনাত্মা চুকপদিতাধিপতি হুম শ্রীদান আগয়া বায়াবাস চদ চন্ডমন মহাসুর হে চুন্ডে হে চন্ড হে মুন্ডে বল বহুলে পরিবার তত্ত্ব গচ্ছাত গত্তা সা সমানিদং লাগ কেশাকেশ্ববদ্ধাবা যদি বা সংশয়দি তদায় শ্রুত সর্বস্ব বিন্নতে হতায় সিংহে চবিনাদিতে শীঘ্র গতং ভীতাতাম ওম নমো চণ্ডিকায় নমঃ ओम जातस्करं परिपष्टं मात्रेण तद्भवे पुण्यं भवत तत्सर्व तत्प्रसाद जनार्दनम सप्तमोऽध्याय सहचूर्णबोध शीर्वाच आज्ञास्ततो दत्ताचण्ड पूर्णपुरगमा चौत्रङ्गबलता युद्रवद्यैदा तातस्ततो देवी विश्वदं व्यवस्थितं शिवस्वरशिलान्द्रे सिंहे महति स्कञ्चने ते दृष्टा तं समादतु बुद्धं च क्रुद्धा आकृष्टा च शिरदनस्तु न तस्सौमि पगा ततो कूपं चकार चम्बिका तनुरेण प्रोति कुपेन चस्य वदनं मुषिवन्नं पुत्तदा विकोटिकुटातिशकुलपुलकदुर्गं काली कलावदनं मिश्रस्त्रिभाषि विचित्र कणगदन नरमला विभूषण दिविच्चर्मवदन शुष्कवं सातिवर्वा अतिविस्तरवदन लीबलनभीषण निम्नाङ्गनतनयन नदारपुरिद्धि उषा सा वेगान विपतिता गतयुद्ध महाशरण शून्ये तत्र सुराणि वक्ष्य तद्बलं वाञ्छि ग्रहं सुग्राही ज्योतकण्डमिदां समादाय कस्तुर मुखे चीवरणं तत्रैव ज्योतं त्रिव्रतं सरसेदिन सह दिके भवते दाशनच्वायत्यातिविरमम् एकं जग्राहुकेशि सुग्रीवामतपर्चवरं पादक्रम च बादमोरस्वन्नमोदे त्रिमुक्तानि च शतानि हस्तं तदासुरे मुखेन जग्राह उषा दशोडमृतन्नोऽपि बलिलं तद्बलं सर्वं सुरणं महात्मना बबुर्जतम शुभंगलकरम ततो जहासादिषु भीमं वरवदे काली करालं कुदशगणतुल उदयतं सुमहासिंहं देवी चरणवादित गीता चाशकेशु सिनाचन अतो मुण्डवाहप दावतं दृष्टाचरणं दाद्यं देववादयत भूमसाकरो गावितगुंसा अतो शेषं ततो सिन्नं दिष्टं चरणं निवादितं मुण्डतो सुमहर्जं दिशो वयजवयपुरं क्षीरचन्द्रस्य। काली च घृतमुन्नमेव च राहो चण्डहास चण्डिकां मया तवत्तपितचण्डमुण्डमाभुजो युद्धजगस्वयं शुभं शुभधर्ष्वासि शिवाच तवानि ततो दिष्टचण्डुर्महासुरो उवाच कालीं कल्याणी कौललितां चण्डिकावाच तस्मात् उन्नतगीततवागुदा चामुण्डचतुरकेता देवी मम विश्वासी। ओम नमो चंडिकाय नमः। ओम नमो चंडिकाय नमः। ओम नमो चंडिकाय नमः। नमो चंडिकाय नमः। नमो चंडिकाय नमः। ऋषिर्वाच अस्तमध्याय रक्तबीजवदः। ऋषिर्वाच चण्डे च निहते दुत्ते पुण्य च विनावतिते बहुबलेषु च शून्येषु क्वैते सुरेश्वर ततो गोपराधिरचेत शुम्बापदवान् सर्वसिद्धाजं दुर्गानामधिदेशः उद्द सर्वबलदुत्त सरसीतुर्धायुध कम्मुनञ्चो तुलसीदिशानुशालपेता कोटिगिरिजानि पञ्चाशरणत्राणि शतकुलानि गणनाय कालका दोरित उज्जङ्कालकितस्पृशरा युद्धाय सज्जाय जातु आज्ञया त्वरित मम इत्यागवशमोदि शुम्भवलिव शासन निजमहासित सहस्रभुवित आयतं चण्डिका दृष्टा तत्सन्नमोतिषमं यमने धरणिकगन्धरं ततो सिंहो महानादमतिर्भगवानिव गन्धशरदानानमिकत्वमभियं सिंहगणं शब्दापुरिमुखा नादिशकाले दत्तशन्नाकायचतुर्दिशं देवी सिंहस्तथा काली सर्वस्य परिवारित एकस्मृतिरूपविनाशसमोषुदिशम् अयमार सिंहनाथं रमेश गुहो विष्णुं तदो यदा तदेव हि साविर्यते महेश्वरी विष्णुत्रिशूलवरधारिणी महावीरया प्राप्ता चण्डरेकविभूषणे कुमारी शक्तिहस्त च मयूरवरवाहना ज्योतमयो हितालम्बिका गुरुपिनी तथैव विष्णुशक्ति गुरुशक्तिदा शङ्खचक्र गदा शङ्ख खड्ग हस्तमायुवे जग्गवराहमुद्रं रूपं व्यापिपते हरे शक्तो शापयो तत्र वराहिं बिभ्रति गौरं नारसिंहस्य बिभ्रति सदैव प्राप्ता तत्र शनक्केव कीर्तनकथसंहति वजहस्ता तथैव वज्राजुपरिस्थिता प्राप्ता शास्त्रेण तथा जता शस्त्रवृषा ॐ तवत परिवीतस्त्रिविश्वनाथशक्तिभिः अनाथवसुरा शीघ्रं ततो देवी सुजातो विनाशकितविरातवीश्वरा चटिका शक्तिरेजा शिवा शक्तिनादे सा साहो दुर्गज्योतिलामेशानपराजिता दूतातं गच्छ भगवान् पश्यं शुम्भं शुम्भय मुहिशुम्भं विश्वमण्डल दानाभवति गर्वित चेच्चन्नो दानवत्सयुद्धाय समुस्थिता त्रिलोकमिन्द्रलवदा देवा सन्तु हो विमुजा यं प्रयात कतलं ज्योति जीवितुमिच्छात बलाबले वादतो चेद्वन्त युद्धकाङ्क्षिण यदा आगच्छतु तिप्रियप्तमच्चिवानि जतो नियुक्ते दुत्तनतया देवा शिवशयं शिवदूति लोको हस्ति विश्वसाकेति मागता देवी सूतवचो देवा सर्वकेदं महासुरा अमर्यपुरिता जोन्मत कातिरिस्थिता ततो पतुमयि सरस्वतास्ति विष्टिवि विश्वदृधातं शिवस्तु देववरय सा च तानो वैतान अलञ्चन्द्रचक्रमराष्ट्रधर जयदुलियादत्त दोन्मुक्तोत्तरमेष्वि दशाग्रस्तता काली सुलोपात। বিদারিতান খডাঙ্গ প্রত্যস্তারিণ কুর্বন্তিবাচরতলা কমণ্ডল জবাক্কেব হত বীজ হত দোষ ব্রহ্মাণি চক্রস্থং যেন যেন কস্মে দাহতি মাহেশ্বরী ত্রিশূলেন তথা চক্রবুষ্টুমি নৃত্যাঞ্জকাল কুমারী তথা শুদ্ধাদি কুমরা কুলি সমাতের শতচতুর্থ দানব হেতু বিদারিতা পিত্তং রুদি রোগ পশ্চিম তূর্ণ পানিদক্ষতা নমস্কার গ্রহতর বক্ষর রাহুত্তা নাপতংসকে চবিদারিতা নকে বিদারিতে সচ্চ পশ্চিম মহাশম নাশমিসারদো নদা পুণ্য দিগম্বর চণ্টহাসুরা শ্রীমতিভূষিতা পেতু বিধিমং পতিসাং চ কলাকশতদা ইতি মাতৃঘলং ক্রুদ্ধং মায়ারেন্দ্র মহাসুর দৃষ্টপায় ধনেষু দেবর্ষণিকা পলায়ন পরায়ণ দিষ্টা তত্তর দিনে যোদ্ধমায় সিদ্ধ রক্তবীজ মহাসুর রক্ত বিন্দু যোধ ভূমমতমতিশয়দ সমুৎপতি প্রতিরস্ত প্রবলস্তু দাসুর ইউদে স গদা পাদিঙ্গ সত্য মহাসুরা তদস্তু সম্প্রজন রক্তবীজং ধারয়ন পুলিশ এষু তস্য সুতং শোণিতং সমস্ত যদাস্তস্ত যাবতমতিতস্য শরীরাৎ রক্তবিন্দ্র তাবন্ত পুরুষা জাতস্য বলবিক্রাম ত্রিচাপি যত্র পুরুষা রক্ত সম্ভব সমং শস্ত্রবিষণম পুনশ্চ বজ্রপ্রাতর অমাত শরীর পরাপবাহ রক্তং রাষ্ট্রজাতশাস্ত্রয় পুষ্টমিশ্রমণে চৈরং চক্রাণি জগানহ গদায় তরে বাসন্তি তমসুরসারম পুষ্ট বিচক্রবিন্দু। ওম নমো চণ্ডিকায় নমঃ, ওম নমো চণ্ডিকায় নমঃ, ওম নমো চণ্ডিকায় নমঃ, ওম নমো চণ্ডিকায় নমঃ, ওম নমো চণ্ডিকায় নমঃ। সুম্মবাদা ঋষির্বাচ নিঃসুম্মং নিহতং দৃষ্টা ভ্রাতরং প্রাণ সম্মিতং হন্যমানং বলং চৈব সুম্মা ক্রুধः ব্রবীত বচা বলাবলে প্রদুষ্টিত মাং দুর্গে গর্ভমাবহ না সংবলমাশ্রিত যুদ্ধে জাতি দেববাচ একে বাহং জগত্তত্র দ্বিতীয়া কা মম পরা পশ্চাৎ দুষ্টমজ্জব বিসপ্তমৎ বিভূতায় তাতো সমস্ততা দেব ব্রহ্মাণি প্রমকলয়ম তস্য দেবাস্তনো জাগরস্তুবাস্তদম্বিকা দেব্যোবাচ অহং বিভূতা বহু বীরিহ রূপেতস্থিতা তৎসংগৃহীतं ময়কৈব তিষ্ঠমেজিস্ত্রভব। ঋষির্বাচ ততে প্রভীতে যুদ্ধং দেবা শুভমশোভয় শतं সর্বদেবানমসুরাঞ্চ দারুণম সর্বস্য শীতে শতস্ততস্তবে তয়র্দ যুদ্ধ ভবত ভূয় সর্বলোকভয়ঙ্করীম দিব্যানিস্ত্রাণি শতশ মুমুচ্ছতে জীবান্নতম্বিকা ভবঞ্চতানি ধৃতন্দস্ত্র প্রতিঘাত কর্তৃভি মুক্তানি তেন চস্তানি দিব্যানি পরমেশ্বরী ভবাঞ্চ দ্বিলেকবাগ্র হুঙ্কার চরণাদিভি ততো শর শয়তে দৈবী মাচ্ছাদয়ত সোহসুর সাপি তৎকুপিতা দেবী ধনুচিচ্ছেষুভি চিহ্নে ধনুষি ধৃতাস্ততা শক্তিমদদে চিচ্ছেদ দেবী চক্রেণ তব সকর্ষিতাম তাতো কর্গমোপাদায় সপ্তদশমানবৎপদাবত্তদা দেবী দৈত্যানামদেশ্বর তুষ্যাবত্তেবাসু কর্মং চিত্তে চণ্ডিকা ধনুর্মুক্তে শীতবানুচর্ম চার্ককরাবলম अदाश सत्ता उदा चिन्नधन विस्वारति जग्राह उद्गारं गौरवम्बिका उदान्नतद जीच्च तदवतच्च उद्गारं निच्यते स्वरे तथापि सोहेब दत्तं मुष्टिमुद्धम भगवान् समुष्टिं पते वश विदधत पुंग देवान्त श्री सा देवी ত্রোলোকনাশ্বকালে তলো বাহার বিহত নিবাদ মহিতরে সদত্তরাজ সহজ পুনরবতত উত্থিত উৎপত্ত চ গগনমাস্থিত তত্রাপি স নিরাদর युधचैन চণ্ডিকা নিযুতং চ তথা দত্ত চণ্ডিকা চ পরশুরাম চক্রোৎপদং সিদ্ধি ভূমি বিস্ময়কারকম ততো নিযুতং শুচিরং কিত্তা তনাম্বিকা সুহা। तत्पातो ब्राह्मयामासुत्यदरणतरे सकिप्तो धरणिन्तपो मुष्टिमुदन्मयगित ब्राहतो दुष्टात्मा चण्डिका निद्रचय तमयातो ततो देवी सर्वदत्तजलस्वरं जगतपते मासो वित्तसूर्णभक्षोषि सगतासु भं देवीशुलगविक्कद चालयं सकलां एति सब्दीपं सापर्पितं ततः पश्यन्नमखिलं तहते तस्मिन् दुरात्मनि जगतशास्त्रमतिभावे निर्वचन भवन्नाम उत्पातमेघा सल्काचे प्रागश्वन्ते समङ्गेयो शरीतो मार्गो वाहन स्थित संस्कृतवातिदे ततो देवगण सर्वे हर्ष निर्भरमानस बभूहन्ते तस्मिन् गन्धर्वलिङ्गं जगु अवदां स्तवन्न नानक्षत्रगण बभू पुनस्ततवाता सुप्रभवदिवाकर जयूलां शान्ता शान्त दीर्घज्योतिष्वाना ॐ जगत्कं परिवष्टमात्रं पुण्यं भवत सर्व तत्प्रसाद। ॐ नमो चण्डिकाय नमः। एकादश स्तुति एकादशोऽध्याय देवी स्तुति। ऋषिर्वाच दिव्यहते तत्र वासुरेन्द्रे सन्नसूरपुण्यपुरगस्तमं कत्तायन तुष्ट लम्बाद विकासभक्तश विकासतश देवी प्रवणहाते पोषिद पोषिद माज्जग क्लेश प्रसीद विश्वेश्वरि पाहि विश्वं तमश्वरे देवी चराचरस्य आधारभूत जगदस्त्वमेका महिषरूपेण च स्तुवासि अपां सर्वस्त्वाय तयाय दावाब्जतं किस्लं बीजे तं वैष्णवसिद्धं बीजा विश्वशबीजं परमाशिवाय सम्महितं देवी समस्ताद तं वे प्रसन्न भूमियुक्तेतु विद्या समस्ता देवी यदा स्त्रियो समस्त सकल जगत्सु ते कया पूर्वस्थितं कातिस्थितिस्तु परावृत्ति सर्वभूताय देवी सर्गमुक्तिप्रदायिनी तां स्थितिस्य कामवन्त परमुक्तयो सर्वस्य बुद्धिर्जनस्य संसदे सर्गवर्धदेवी नमस्ते कलाकष्टदिरूपेण परिणमदायिनी विश्वस्य वरदशक्तिनाय नमस्ते सर्वमङ्गलमङ्गल शिवे सर्वत्र सर्वत्र मुखे गौरीनाय नमस्ते स्थिति विनाशन शक्तिमति सनातने गुणाश्रय गुरुमयिनाय नमस्ते शरणागत दिनात्म परित्राणमय सर्वस्येत हरदेवीनाय नमस्ते हंसयुक्त विमानस्थ ब्रह्मानन्द कुशान्त कोरिके देवीनाय नमस्ते त्रिशूलचन्द्रहेधर महाभीषवाहिनी माहेश्वरनाय नमस्ते मयूर कुकुटवेदे महाशुद्रहंगे कुमारी मुखनाय नमस्ते शंख चक्र गदा संग गीत परमाय वशीद वश्यनाय नमस्ते गीत महाचक्रे दर्शन वसुंदरे मायारूपिणी शिवनाय नमस्ते निशिंगार हन्तुं दत्तकदमे त्रिलोकतारशेतराय नमस्ते किरीटिनि महाप्रदेशस्वरञ्जले पितृपान हरिचन्द्राय नमस्ते शिवन्तो सर्वेन महाबले गौरव महावीराय नमस्ते नमस्ता करलवदने शिरोलविभूषणे चामुण्ड मुण्डवदनाय नमस्ते लक्ष्मी लज्जे महाविद्ये चन्द्रे मुष्टे ध्रुवे महारक्ति महाविद्यानाय नमस्ते मे देशस्थ पर भूति प्राप्त तपसी नियते तं हृदयनाय नमस्ते सर्वस्व सर्वस्व सर्वदेव वयस्तुराहि नो देवी दुर्गे नमस्ते एतत्तमतं समूलोचन वशिदं पातुं सर्वतमगताय नमस्ते जला करलावत ग्रवशिषाशूरसुदनं त्रिशूलं पातु नो विद्यवतिका नमस्ते हिनस्तुतत्तो तदां श्रीशरणविजया जगत सकण्ड पातु देवी पपहर सुतानिव वसुरा श्रीग वशाङ्गो चिकर्जले शूर्वाय करगभवते चण्डिका तङ्गतवयं रोगानुशनवंशि तुष्टानुष्टादुषिता कमल सकलविष्टं तमास्थितं अभिवृण्णं तमास्थितं प्रयान्ति एतत् प्रीतं यत् कदलं त्वयायातु धर्मादिं देवहाशुणं रूपेकरो अनुगदात्मत्निं कितं वितत्पगतकन्या विद्याशु शस्त्रविवेदेवे शब्देषु भक्तेषु जगदन्ना ममत्तगन्धे महङ्गारे भीमाय तद्विश्वं रक्तांश द्विषाच नागयत्रो दश्मीयात्रो नवानुलयत्रो तताप्तिवत् ततिस्तं परिवश्विश्वं विश्चेतं परिवाशिविश्वं विषाद्यतरद्विश्वं विशेषवन्द भवति भवति विशाश्रेते भक्ते नम्ना देवी प्रसिद्ध परिवार हरिवीते नित्यं सदा सुरसाधाव दानगुणविशुद्ध अभानि सर्वजगं सुसौम्यासु उत्पाक्त पाकजिन्दं हंसं प्रदां पुष्टं देवी स्थानि तिलको वासिनि विद्युल्लकरं वरद भव दिव्युवाच वरदाहं सुरगण वरं यं मनसच्चर तं वृणं रक्षामि जगत्मुखरं दिव्युवाच सर्वमाधवशमणं त्रिलोकसकलेश्वरी एवं कार्य वजपरिविनाशं दिव्युवाच भविष्यप्राप्त अष्टविंशतियुगे शुम्भ निशुम्भ च बाणभूत्पात महासुरो नन्द गोप गृहे যশোদা গর্ভসম্ভবা তদস্থ নৈস্বামী বৃন্দাজল নিবাসিনী পুনরতিভদ্রেণ রূপেণ বিধিবিধানে অত্যন্ত স্বামী ব্রহ্মদানবান ভোক্তান্তর্জান ধ্যান প্রবৃত্ত মহাজন রক্তস্বামী ধার্মিক শুভবা। ততো মাং দেবতা স্বর্গে মুত্যুলোক মানবা স্তোন্তে বাজ্যিষ্যান্তি শতং রক্তদেব ভূয়চ্চ শব্দ বার্ষিকাবলা বিশ্রামরম্যসি উইরি সংস্থাদা ভুমা ততো শতনো দত্রাণস্বামী এরণম ক্ষিপ্ত শান্তি মনুজা শতক্ষমিতি মন্তদ ততো মুখিলং লোকাত্ম সমোদ্ভবে স্বামী সূর্য সকরাবৃশ্চ পরদর্গে শকম্বরিতি বিকাতিং ইয়াদা তদা ইসমহং ভূমি তত্রেবং চমদিস্বামী দুর্গাবাক্য মহাসুরম দুর্গা দেবী বিকাতং তস্মিনং স্বাতি পুনঃস্বাহং চদাভিবং ধ্রুবং দিত্তৈবাচল রক্ষাংশকৈ স্বামী গুণাং ত্রাণকরণ তদা বঙ্গুণে সর্বে তেষন্দ্রমনুভূতয়ো বিমা দেবী বিকাতং তস্মিনং স্বাতি জতাদুরস্তুক মহাবেদকস্যাদি তদাহং রাবণং রূপং কিত্তা সঙ্গে শেতবোধম ত্রিকৈশাইতাতেবসুরম রামচমং লোকসুবিষ্ণু সর্বদ ইতং যদা যদা পাদজনপদপশ্যাদি তদা তদা বেদ জহং করিষ্যামরি শঙ্কায়। ওম নমঃ চণ্ডিকায় নমঃ, ওম নমঃ চণ্ডিকায় নমঃ, ওম নমঃ চণ্ডিকায় নমঃ। দ্বাদশোধ্যায় দেবস্তু মাহাত্ম দিব্যবাচ এবিয়স্তু জমাং নিত্যং তসঞ্চ সমাহিত তস্যং সকলং বাদং সবশিংশয়ং মধুকোষার্থং ঐশকাতরং কীর্তিস্বান্তি যে তদ্বদ বাদং সুমনি শিব অষ্টিমাঞ্চং নবঞ্চেকতশ চুষ্বান্তি চৈব জীবত্তা মম মাহাত্মতমং তেষাং দুষ্কৃতং কিচিৎ দুষ্কৃত তন চাবল ভবিষ্যাদিনদ্রং ন চুষ্টুবিয়জানম শত্রুতনময়ং তস্য দস্যতবা ন রাজ্যত ন শস্ত্রালো তয়ো আগাত কদাচি সংস্বাদি তস্মাদ মহাত্মা গণিতং সময়ে চতুর্ভ্রান্তে সদা বক্তা পরং শস্ত্রহিতং উপাসংস্তু অবসদ্ভবন তদা তীব্রোৎপাদং মায়তং সমন্বয়ং যত্র তত্র মুচ্যতে সম্মঙ্গ নিত্যম আয়তন মম সদা ন তত্ত্বং স্বামি সন্নং তত্ত্বমে স্থিতং বলিপ্রদান ভুজং রাজ্য মহোৎসব সর্বং মম চরিতমুচ্চয় সর্বচ জনতা জনতা ভাবি বলিভুজং তথাখিদं কৃত্বামহং কৃতপুণ্যহং তথাখিদं সৎকালে মহাভুজকৃতবাস্যি তস্যং মম মহাত্মং সুতভক্তি সময় সর্ববাধা বিনির্মুক্ত ধনধান্য সুদানিত মনুষ্যানমত্প্রসাদ ভবিষ্যৎ সুতা ভবত মহাত্মং তথা চ প্রতিশুভ পরাক্রম যুদ্ধেষু জায়তে নির্ভমান বিভব শঙ্কায়ং यान्ति कल्याणमुद्यते नन्दचकूलं पुंसं महात्मवसेनुतं शान्तिकर्मणे सर्वत्र तथा दुःस्वप्नदर्शने गहविराशि जोग्राशु महात्मस्मरणं वसर्गाशमं यान्ति गहविराचि दारुणा दुःस्वप्ननिमिदर्शुजायते बालग्रहाभिभूतानं बलालं शान्तिकारकं सङ्गातवेदेन च निरं मुक्तिकर्तृमं दुर्बलत्रामसानं बलहानिकरं परं नक्कभूतविषधरं पठदोषं सर्वं मम महात्मं सन्निधिकारकं पशु पुष्पार्कदुर्वज गन्धदीपतस्सत्तमे प्राणं भोजनमहे पोक्षणीयरहन्निशम् अन्यच्च बीजभोगे प्रदानशुभशनया पीतर्मिक्रियते शस्मिन् शक्तिते सुचरिते श्रोते सूतं हरति पपानि तथा रोगं प्रदिशति रक्काङ्गी करतो भूत भजमङ्गितं मम युद्धेषु चरितं यान्ये दुष्टदत्तनिर्वहं तस्मिन् श्रुते परिकृतं वयं पुंसा न जायते विश्वमे स्थिते याचु याचि ब्रह्मणा च तस्तु प्रजितुमति अन्नप्रान्तर्वापि दवङ् परिवार दुष्यवीवापीत शून्यगृहीत वापि शत्रुभि सिंहवेगं आतो पवनवनस्तवि रकाकुद्रवाक्तव आगुण्डित भवतेन स्थितबुद्धि महन्नवे पतस्तुभाविशस्तेषु रंगविशदानि सर्वदा शुभ्राशु वेदान विद्योति शरणमुच्चरितं नरमुच्चरितं शङ्करात्।